यस्य देवे परा भक्तिर्यथा देवे तथा गुरौ तस्यैते कथिता ह्यर्थाः प्रकाशन्ते महात्मनः। भक्त्यर्थान्यखिलान्येव भक्तिर्मोक्षाय केवला मुक्तानामपि भक्तिर्हि नित्यानन्दस्वरूपिणी ज्ञानपूर्वः परस्नेहो नित्यो भक्तिरितीर्यते इत्यादि वेदवचनं साधनप्रविधायकम्। निःशेषधर्मकर्ताप्य भक्तस्ते नरके हरे सदा तिष्ठति भक्तश्चेद् ब्रह्महापि विमुच्यते। धर्मो भवत्यधर्मोऽपि कृतो भक्तस्तवाच्युत पापं भवति धर्मोऽपि यो न भक्तैः कृतो हरे। भक्त्या त्वनन्यया शक्या अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। अनादिद्वेषिणो दैत्या विष्णो द्वेषो विवर्धितः तमस्यन्धे पातयति दैत्यानन्ते विनिश्चयात्। पूर्णदुःखात्मको द्वेषः सोऽनन्तो ह्यवतिष्ठते पतितानां तमस्यन्धे निःशेषसुखवर्जिते। जीवाभेदो निर्गुणत्वम् अपूर्णगुणता तथा साम्याधिक्ये तदन्येषां भेदस्तद्गत एव च।